चोद्यते अथ दर्शपूर्णमासौ नामनि कर्मणि व्याख्यास्यामि। तत्र दर्श इति लोके अमावास्या उच्यते। न दृश्यते चन्द्रः सूर्येण संगतत्वात् इति दर्शशब्दो व्युत्पन्नः, विपरीतलक्षणया व्युत्पन्नः, अदर्श एव दर्शः अभूत्। यस्मिन् क्षणे सूर्येण चन्द्रः संगतः तत्क्षणं दर्श इत्युच्यते। तद्वर्ति अहोरात्रोपि तेन दर्शशब्देन उच्यते, यतः तथैव शास्त्रेषु दर्शतिथेः ज्योतिषशास्त्रे निर्णीतत्वात्। यस्मिन् क्षणे सूर्येण संगतः चन्द्रः अस्ति तत्क्षणं दर्शः, तत्क्षणं यस्मिन् अहोरात्रे अस्ति स अहोरात्रोपि दर्शः, तस्मिन् अहोरात्रे दर्शाख्ये अहोरात्रे क्रियमाणं कर्मापि दर्शः। एवं लक्षणया दर्शशब्दः अत्र कर्मणि रूढः। एवं पूर्णः मासः, मास इति चन्द्रमसु आख्या, पूर्णः मासः चन्द्रमाः यस्मिन् क्षणे स पूर्णो मासः, तद्वर्ति अहोरात्रोपि पूर्णमासः, तस्मिन् अहोरात्रे क्रियमाणं कर्मापि पूर्णमासेन उच्यते। एवं दर्शपूर्णमासु इति कर्मनामनि सम्पन्ने। अथ अमावास्यायां क्रियमाणं कर्म दर्शशब्देन उच्यते, पौर्णमास्यां क्रियमाणं कर्म पूर्णमासशब्देन उच्यते इति निर्णयः अभूत्। तत्र एतौ दर्शपूर्णमासौ प्रकृतियागौ इति श्रुत्या मन्त्रब्राह्मणाभ्यां सूत्रकारैश्च निर्णीतः। तत् अतः श्रुतिः प्रथमं दर्शपूर्णमासयोरेव मन्त्रम् आरभत, इषेत्वर्जेत्वा इत्यादयः। सूत्रकारोऽपि तमेव प्रथमं व्याख्यास्यति, अथातो दर्शपूर्णमासौ व्याख्यास्यामः इति श्रौतसूत्रस्य आरम्भे। दर्शपूर्णमासौ प्रकृतियागौ इति उच्येते। कोऽयं प्रकृतियागौ नाम यत्र सर्वाणि अङ्गप्रत्यङ्गानि उपदिष्टानि प्रधानहविषा सह सा प्रकृतिरित्युच्यते। केवलं विशेष एव यत्र उक्तः, अङ्गप्रत्यङ्गानि प्रकृत्या गृह्यते स विकृतियागः इति मीमांसाशास्त्रे निर्णयः कृतः। दर्शयागे आग्नेयः पुरोडाशः इन्द्रस्य दधि इति प्रधानं हविः, पूर्णमासयागे आग्नेयपुरोडाशः अग्निशोमीयः पुरोडाशः प्रजापतेः आज्यस्य उपांशुयागः प्रधानहवींषि। श्रुतिः एवमस्ति, यदा अग्नियो अष्टाकपालोमा वास्यायाञ्च पौर्णमास्याञ्च अच्युतो भवति। आग्नेयः अष्टाकपालः अमावास्यायां दर्शेष्ट्यां पौर्णमास्यां पूर्णमासेष्ट्यां च अच्युतः च्युतिरहितः उभयत्रापि भवेत्। अतः आग्नेयः पुरोडाशः अत्र प्रथमं हविः, द्वितीयः अग्निशोमीयः। अग्निशोमीयमेकादशकपालं पूर्णमासे प्रायच्छत् इति श्रुतिः अग्निशोमीयः पुरोडाशः पूर्णमासे प्रधानं हविः इति दर्शयति।
जामिवा एतद्यज्ञस्य क्रियते यदन्वञ्चौ पुरोडाशा उपागुंषु याजमन्तराय यत्यजामित्वाया इति श्रुतिः पुरोडाशयागयोर्मध्ये उपांशु याजम् आज्यहविषा यागमपि विदधाति तत्र देवतापि प्रजापतिः विष्णुः अग्निशोमौ इति विकल्पेन भिन्नभिन्ना वेदशाखासु उक्ताः अतः स उपांशुयागः आपस्तम्भमतेन केवलं पौर्णमास्यां भवति बोधायन आश्वलायनाभ्यां तु उभयत्रापि विहितः एवम् आपस्तम्भमतेन पौर्णमास्याम् अग्निः उपांशुयागस्य देवता प्रजापतिः अग्निशोमौ इति देवतात्रयं भवति अमावास्यायाम् अग्निः इन्द्रः ऐन्द्रं दधि इन्द्रस्य दध्नः एवं तत्र आख्यायिका विद्यते वेदे इन्द्रं वृत्रञ्ज ग्निवागुं संमृदोऽभिप्रावेपन्ता इन्द्रः वृत्रं हतवान् तत्र तस्य सैन्यं यदासीत् तत् इन्द्रोऽपि अवेपन्त कम्पनमकुर्वन् स एतं ऐन्द्रस्य दध्नः यागं श्रुतिः एवं विदधाति इन्द्रः वृत्रं हत्वा देवताभिश्च इन्द्रियेण च व्यार्ध्यत स्वदेवताभिः स्वपरिवारदेवताभिः इन्द्रियेण स्वशक्त्या च व्यार्ध्यत विगतोऽभूत् स एतम् आग्नेयमष्टाकपालम् अमावास्यायाम् अपश्यत् ऐन्द्रं दधि तदा सः अमावास्यायाम् आग्नेयमष्टाकपालम् ऐन्द्रं दधि च एतत् द्वयं दृष्टवान् एताभ्यां द्वाभ्यां साध्यं यागं दृष्टवान् इत्यर्थः तन्निरवपत् ततो वीस देवताश्च इन्द्रियञ्च अवारुन्ध ततः सः देवताः अपि प्राप्तवान् इन्द्रियशक्तिमपि प्राप्तवान् अतः आग्नेयो अष्टाकपालः अमावास्यायां यत् आग्नेयो अष्टाकपालो अमावास्यायां भवति ऐन्द्रं दधि देवताश्चैव तेनेन्द्रियञ्च यजमानः अवरुन्धे अतः आग्नेयो अष्टाकपालः ऐन्द्रं दधि च